प्रियञ्च मे कामश्च मे कामश्च मे सौमनसश्च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे मगश्च मे संविच्च मे ज्ञाप्यञ्च मे सूश्च मे प्रसूश्च मे शीलञ्च मे लयश्च मृतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवादुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे सुगन्धञ्च मे शयनञ्च मे सुषा च मे सुदिनञ्च मे। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते रुद्राय नमस्ते अस्तु नमस्ते अस्तु धन्वने बाहुभ्यां या तैषु शिवतमा शिवं बभूव ते धनुः शिवा शरव्याया तवतया नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी यानस्तनुवासन्तमया गिरिशन्तामिचाकशीः यामिषं गिरिशन्तहस्ते विवर्षस्तवे शिवां गिरित्रतां कुर्माहि गुंसेः पुरुषं जगते शिवे न वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असते अद्यवोचरदिवक्ता प्रथमो दैव्यो अभिषक् अवीयश्च सर्वा आञ्जम्बयन् सर्वा आश्चयातु धान्यः अरुण उत बभ्रुः मङ्गलः ये क्षेमागुं रुद्रा अभितो दिक्षुश्रुता सहस्रशो वैशागुं हेड ईमहे असव्यो सपत्नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वान्नोहन्तेभ्यो करन्नमः। प्रमुञ्चदान्वनस्त्वमुपयोरात्र्योर्ज्यां याश्च ते हस्त इषवः पराता भगवो वप अवतत्यदनुस्त्वगुं सहस्राक्षशतेषु ते निशीर्षल्याणां मुखा शिवो नः सुमना भव विध्यन्तनः कपर्दिनो विशल्यो भाणवागुम् उत अनेशन्नस्येषव।